आदिशङ्कर अभिज्ञानशाकुन्तलं काव्येषु नाटकं रम्यं तत्र रम्या शाकुन्तला इत्युक्तिः प्रसिद्धा। विश्वप्रसिद्धं कालिदासकृतं नाटकं भवति अभिज्ञानशाकुन्तलं। राजा दुष्यन्तः शाकुन्तला च नाटकस्य अस्य नायिका नायकौ। नाटके 7 अङ्काः सन्ति। शकुन्तलस्य मूलकथा महाभारतात् उद्धृतं भवति। महर्षिः कण्वः अनसूया प्रियंवदा सर्वदमना च इतरकथापात्राणि। कालिदासस्य सर्वोत्कृष्टं कृतिः भवति शाकुन्तलं। तत्र 4थः अङ्कः सुप्रधानं भवति। तत्रस्थम् एकं श्लोकं भवति। पातुं न प्रथमं व्यवसति जलं युष्मासपीदेषु या नादत्ते प्रियमण्डनाभिभवदं स्नेहान् या पल्लवम् आद्येव कुसुमप्रसूतिसमये यस्ता भवत्यस्तवा सोऽयं याति शकुन्तला पतिगृहं सर्वैरनुज्ञायताम्। धन्यवादः।